संस्कृत भाषा निरतेभ्यः प्रियेभ्यः संस्कृत साप्ताहिकीति कार्यक्रमस्य श्रोतृभ्यः नमस्कारः। अहमस्मि कार्यक्रमस्य उद्घोषकः पुनीत त्रिपाठी। सर्वादौ सुभाषितवचनमेकं शृण्मः। मनःशुद्धि विषयकं सुभाषितं प्रस्तौति अस्माकं सहयोगिनी साधना शर्मा। सर्वयज्ञेषु यत् पुण्यं सर्वतीर्थेषु यत् फलं तत्फलं समवाप्नोति मार्गशीर्षे कृते सुत। श्रोतारः, भगवत्कृपाप्राप्तये साधुभिः अनेके मार्गाः अन्वेष्टिताः। तेषु मार्गेषु अन्यतमास्ति देवस्तुतिः। तामेकां स्तुतिं स्वीकृत्य अत्र उपस्थितास्ति अस्माकं सहयोगिनी मुदिता वेतालः। या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। प्रियाः श्रोतृवृन्दाः, श्रुतास्माभिः सुमधुरा स्तुतिः। अधुना देशविदेशयोः समसामयिकवार्ताः, अन्ताराष्ट्रियवार्ताः, क्रीडावार्ताः च समादाय आगच्छति अस्मदीया सहयोगिनी ऋचा झा। बिहारस्य प्रथमचरणस्य विधानसभा निर्वाचनार्थं मतदानं सम्पूर्णम्। अस्मिन् चरणे 18 मण्डलेषु 21,100 मतदानं जातम्। तेषु क्षेत्रेषु पटना, वैशाली, नालंदा, भोजपुर, मुंगेर, सारण, सिवान, बेगूसराय, लखीसराय, गोपालगंज, मुजफ्फरपुर, दरभंगा, मधेपुरा, सहरसा च सम्मिलिताः आसन्। तत्रैव राज्ये द्वितीयचरणाय मतदानम् अस्मिन् एव मासे 11 दिनाङ्के भविष्यति। प्रधानमन्त्री श्री नरेन्द्र मोदी नवदिल्ल्यां वन्दे मातरम् इति राष्ट्रगीतस्य सार्धैकशतवर्षपूर्त्यवसरे वर्षव्यापी स्मृत्युत्सवस्य उद्घाटनं कृतवान्। संस्कृति मन्त्रालयेन अस्मिन् मासे 7 दिनाङ्कात् आरभ्य आगामि वर्षस्य नवम्बर मासस्य 7 दिनाङ्कपर्यन्तं राष्ट्रव्यापी कार्यक्रमस्य आयोजनं कृतम्। विदेशमन्त्री डॉक्टर एस जयशंकरः अवदत् यत् भारत जापान देशयोः सहभागित्वेन भारत प्रशान्त क्षेत्रीय सामरिक स्थिरतां वर्धयति। नवदिल्ल्यां 8मं भारत जापान हिन्द प्रशान्त मञ्चं सम्बोधयन् डॉक्टर जयशंकरः अवदत् यत् भारत जापान सहभागित्वेन शक्तेः लाभम्, आपूर्ति श्रृङ्खलायाः सुदृढीकरणं, कृत्रिम बुद्धिः, स्वच्छोर्जा, अन्तरिक्षं सदृशेषु निवेशेषु ध्यानं केन्द्रितं भवेदिति। प्रियाः जिज्ञासवः, सम्प्रति आगता ज्ञानविज्ञान प्रभागवेला। अद्य अस्मिन् प्रभागे कः अस्ति विशेषज्ञः विशेषज्ञा वा जानीमः। सुरेशेन सह महोदयेन साधितः साक्षात्कारः अस्मिन् प्रभागे प्रस्तूयते। आगच्छन्तु शृण्मः तावत्। बृहत् साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः। प्रियाः सुरभारती समुपासकाः श्रोतारः, महामाङ्गल्यप्रदे मार्गशीर्षमासे एकवारं पुनः साक्षात्कार प्रभागे भवतां समेषां स्वागतम्। मित्राणि, आकाशवाण्यां संवादाय अद्य अस्माभिः सह विराजन्ते दिल्ली विश्वविद्यालयान्तर्गतं विवेकानंद महाविद्यालये संस्कृत विभागे विभागाध्यक्षा डॉक्टर कामिनी तनेजा महोदयानां हर्षातिरेकाभिनन्दनवचोभिः आकाशवाणी पक्षतः अहं सुरेश चन्द्र शर्मा हार्दिकम् अभिनन्दनं स्वागतं च करोमि। नमो नमः सर्वेभ्यः एवं धन्यवादः महोदय। अत्र आगत्य अहम् अतीव प्रसन्ना जाता। संस्कृतं मम प्राणः, संस्कृतमेव मम अभिमानः।
मान्य महोदये, संवाद प्रभागस्य एतस्य प्रथमे अंशे प्रश्नः यत् संस्कृत शब्दस्य का व्युत्पत्ति, संस्कृत भाषायाः का विशेषता, का च उपयोगिता इत्यस्मिन् विषये भवतां किम् अभिमतं श्रोतारः ज्ञातुमिच्छन्ति। संस्कृता परिशुद्धा, परिष्कृता, परिमार्जिता, व्याकरण आदि दोष रहिता भाषा संस्कृत भाषा निगद्यते। सम उपसर्ग पूर्वकात् क्रीधातुः निष्पन्नोऽयं शब्दः संस्कृत भाषा इति नाम्ना कथ्यते। सर्वविध दोष शून्यत्वम् आदियं भाषा देववाणी, गीर्वाणवाणी, वाक् भारती, सुर भारती, अमृतवाणी इत्यादिभिः अनेकैः शब्दैः संबोध्यते। एषा भाषा भारतस्य प्राणभूता भाषा वर्तते। सर्वासां भाषाणाम् इयं जननी। एषा भाषायामेव सर्वे वेदाः, उपनिषद्ग्रन्थाः, आरण्यकः, रामायणं, महाभारतं, भगवद्गीता इत्यादिः प्राचीनग्रन्थाः उपलभ्यन्ते। इयम् अतीव वैज्ञानिकी भाषा अस्ति। अस्याः पाणिनि प्रणीतं व्याकरणम् अतीव वैज्ञानिकम्। यस्य साहाय्येन अद्यापि वयं तान् पुरातन ग्रन्थान् अवबोधुं शक्नुमः। संस्कृत भाषा केवलं शब्दानां संकलनं नास्ति, अपितु संस्कृतस्य प्रत्येकस्य शब्दस्य, श्लोकस्य, मन्त्रस्य वा भावः अस्ति, ऊर्जा अस्ति, सकारात्मक तरंगाः च सन्ति। मनसि प्रकाशं, संस्कारं, चेतनां च प्रसारयति। प्रत्येकः ध्वनि चेतनां स्पृशति, मनोबलं वर्धयति, आत्मविश्वासं च जनयति। एकम् उदाहरणं वदामि। यदा कोऽपि मनुष्यः गृहे देवालये प्रतिदिनं ओम नमः शिवाय जपति इति मनः शान्तं भवति, ध्यानं सजीवनम् अनुभवति च। बहु सम्यक्तया प्रतिपादितम्। महोदय, सम्प्रति प्रश्नः यत् कतिपये मन्यन्ते यत् संस्कृत भाषा अस्तित्वइदं कथं शक्ति। एषा भाषा केवला प्राचीनतमा अस्ति, न नूतना। भवती किं मन्यते, ज्ञातुमिच्छामः। संस्कृत भाषा देवभाषा इति प्रसिद्धा। एषा भाषा केवला वाणी न, अपि तु शब्द ब्रह्मीति स्वरूपम्। प्रत्येकः शब्दः मन्त्रवत् शक्ति सम्पन्ना। शब्दो हि ब्रह्म इति वचनम् अस्य प्रमाणम्। संस्कृतं न केवलं संवादाय किन्तु आत्मसंवादाय अपि सशक्ता भाषा अस्ति। यत्र शब्दः शुद्धः तत्र भावः शुद्धः। अतः संस्कृतं मनः शुद्धये आत्मसाक्षात्काराय, संस्काराय, संवर्धनाय च श्रेष्ठं साधनं वर्तते। एकम् उदाहरणं वदामि। तन्मे मनः शिव संकल्पमस्तु। एतस्य मन्त्रस्य पंक्ति आत्मसाक्षात्काराय, पर कल्याणाय च प्रेरयति। एषा भ्रान्ति मिथ्या अवधारणा च अस्ति। संस्कृतं यद्यपि प्राचीनतमा, तथापि तदेव तस्य नूतना अद्यापि सुरक्षिता। अस्य तर्कशास्त्रीयं व्याकरणं युक्तिपूर्णं वाक्यरचनायाम् अद्वितीयम् अद्भुतम्। विज्ञानं, गणितम्, आयुर्वेदः, नाट्यशास्त्रं, योगशास्त्रम् एते सर्वे संस्कृताधारिता एव सन्ति। नासा संस्थायामपि वैज्ञानिकाः वदन्ति संस्कृत इज द मोस्ट साइंटिफिक लैंग्वेज सुटेबल फॉर कंप्यूटर प्रोग्रामिंग। आंग्ल भाषायां लिख्यते यथा BUT बुट परं पठ्यते बट, एवमेव PUT पुट पुनः बटवट पट न पठ्यते। एवमेव अनेकानि भाषायाः उदाहरणानि सन्ति। परं संस्कृतम् एवं स्थितिः न। संस्कृतम् एव सा भाषा यत् लिख्यते तदेव पठ्यते। अतः संस्कृत संगणकाय अतीव उपयुक्तमा भाषा अस्ति। आर्टिफिशियल इंटेलिजेंस, मशीन लर्निंग, रोबोटिक्स क्षेत्रेषु संस्कृतस्य प्रयोगाः सम्भाव्याः। नासा इति मन्यते लैंग्वेज ऑफ फ्यूचर कॉम्पिटिशन संस्कृत इति नाम्ना अभिधत्ते। अतः संस्कृतं केवलम् इतिहासस्य भाषा न, अपि तु भविष्यस्य अपि दिशा। महोदय, सम्प्रति प्रश्नः यत्
विद्यार्थिभ्यः बालेभ्यश्च संस्कृताध्ययनं किमर्थम् आवश्यकं वर्तते इत्यस्मिन् विषये अस्माकं श्रोतारः ज्ञातुमिच्छन्ति। प्रत्येक मानवेभ्यः विद्यार्थिभ्यः च संस्कृतम् अध्ययनम् अति अनिवार्यम्। संस्कृत अध्ययनं विद्यार्थिनां केवलं पाठ्यविषयः नास्ति, अपि तु जीवनदर्शनः। एकः श्लोकस्य सारं वदामि। विद्या ददाति विनयम्, विनयात् याति पात्रताम्। संस्कृतं संयमं विवेकं सुहूषणतां च शिक्षयति। एषा भाषा विद्यार्थी जीवने शुद्धता, तर्क शक्तिं, संस्कार बलं च वर्धयति। आधुनिक युगे संस्कृत अध्ययनं विद्यार्थिनां कॉग्निटिव क्लैरिटी एवं इमोशनल स्टेबिलिटी ददाति। संस्कृतं पाठका केवलं ज्ञानी न, अपि तु सज्जना भवति। संस्कृतं पठित्वा मनुष्यः केवलं विद्वान् न भवति, अपि तु संस्कारी भवति। मातृदेवो भव, पितृदेवो भव, आचार्य देवो भव, धर्मं च सत्यं वद इति संस्कृत माध्यमेन एव बाल्यकाले संस्कृतज्ञाः शिक्षाम् आत्मसंवर्धनाय विकसति। अद्य युगः यद्यपि डिजिटल कृतः, तथापि संस्कृतस्य स्वरः पुनरपि आकाशे निनादयति। संस्कृत वार्ता, संस्कृत रैप गीतानि, संस्कृत पॉडकास्ट सर्वत्र संस्कृत पुनरुत्थानं प्राप्नोति। भारतस्य संस्कृत आधुनिक काले संस्कृतं नवचेतनां प्राप्नोति। भारतस्य कर्णाटक राज्ये मत्तूर ग्रामः प्रसिद्धः, यत्र जनाः प्रतिदिनं संस्कृतेनैव भाषन्ते। होसहल्ली ग्रामे अपि संस्कृतं जीवनशैलीव प्रवर्तते। अतः संस्कृत भाषा न केवलं कठिना, अपि तु स्वल्प प्रयासेनैव संस्कृतं पठित्वा अहं राष्ट्रस्य जातिश्च उन्नति कर्तुं शक्यते। कथितमपि भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिश्च। मान्य महोदय, संवाद प्रभागस्य एतस्य अन्तिमे अंशे प्रश्नः यत् संस्कृत भाषायाः राष्ट्रे संवर्धने केन प्रकारेण योगदानं भवत्याः संस्कृतानुरागिभ्यः संस्कृतप्रेमिभ्यश्च अन्ते सन्देशः कः इति ज्ञातुमिच्छामः। संस्कृत भाषा राष्ट्रस्य एकता सूत्रे बध्नाति। एषा भाषा राष्ट्र संवर्धने अपूर्वं योगदानम् अपि ददाति। गीता, उपनिषदः, रामायणं, महाभारतम् एते भारतीय सांस्कृतिक ऐक्यं प्रदर्शयन्ति। संस्कृतं नागरिकेषु आचार शुद्धि, कर्तव्यबोधः तथा राष्ट्रनिष्ठा उत्पद्यते। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः। उदार चरितानां तु वसुदैव कुटुम्बकम्। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। समगच्छध्वं संवदत्वं संवमनांसि जानताम्। देवा भागं यथा पूर्वे समजनानाम् उपासते। एतानि उदाहरणानि माध्यमेन भारतीय संस्कृति परंपरा, शिक्षा, कला, संगीत तथा विज्ञान से उद्धारः कर्तुं शक्यते। संस्कृतिज्ञः भारतीय सांस्कृतिक चेतनम् अनुभवति, राष्ट्रं समृद्धं च भवति। एषा भाषा कृते मम अन्तःकरणात् केवलम् एकः सन्देशः जायते। संस्कृतं नित्यं पठन्तु, संस्कृत्या जीवितं सुशोभयन्तु। संस्कृत ज्ञानं सर्वमानवतां लभ्यताम्। संस्कृतं भाषा यदि जीवति तर्हि भारतस्य आत्मा जागरूकः भवति। संस्कृतं पठन् युवः, शिक्षकः, विद्यार्थी च सुसंस्कृतं व्यक्तित्वं, राष्ट्रनिष्ठा तथा वैश्विक सांस्कृतिक चेतना अनुभवति, समृद्धं करोति च। कथितमपि सोऽहमस्मीति निश्चायकं संस्कृतम्। भेदवादे शिवं सायकं संस्कृतम्। एकमेवाद्वयं बोधकं संस्कृतम्। सर्वदा संशोधकं संस्कृतम्। सर्वदा सत्य संशोधकं संस्कृतम्। जयतु संस्कृतं, जयतु भारतम्। भवत्या प्रतिपादितैः ख्यापितैः विद्वद्वचोभिः वयं धन्याः।
एकवारं पुनः आकाशवाणी पक्षतः भवतीभ्यः हार्दाः धन्यवादाः, सादरं प्रणामाः, नमो नमः। बहु धन्यवादः सुरेश चंद्र महोदय। अद्य मम सौभाग्यमस्ति यत् संस्कृत भाषा विषय विचारान् प्रस्तुतम् अवसरं प्राप्त। धन्यवादः। श्रुतः अस्माभिः ज्ञानप्रदः साक्षात्कारः। प्रियाः बान्धवाः, अशेषे हि देशे संस्कृत भाषाम् अवलम्ब्य भूरिशः कार्यक्रमाः आयोज्यन्ते। तेषां कार्यक्रमाणां विवरणं प्रस्तौति अस्माकं सहयोगी जतिन शर्मा। अखिल भारतीय कालिदास समारोहस्य पंचमे दिने संस्कृत साहित्यस्य संस्कृतेश्च अद्भुत संगमः दृग्गोचरीभूतः। बुधवासरे सम्पन्नेषु कार्यक्रमेषु संस्कृत कविताभिः, शोध संगोष्ठिभिः सहैव सांस्कृतिक अभिनयैः महाकवेः कालिदासस्य काव्यवैदग्ध्यं भारतीय संस्कृतेः उत्कृष्ट स्वरूपञ्च समुद्भासितम्। समग्र राज्यात् शतशः टीजीटी संस्कृत अभ्यर्थिनः गुरुवासरे ओडिशा कर्मचारी चयनायोग कार्यालयस्य पुरतः संस्कृत शिक्षक पदेभ्यः योग्यतासूची प्रकाशने विलम्बमालक्ष्य विरोध प्रदर्शनं कृतवन्तः। कार्तिक कृष्ण द्वितीयातः पञ्चमी पर्यन्तं, तदनु नवम्बर मासस्य 7 दिनाङ्कात् 9 दिनाङ्कं यावत् कोयम्बतूर नगरे संस्कृत भारत्याः तत्त्वावधाने अखिल भारतीय कुटुम्ब सम्मेलनम् इत्याख्यः भव्य समारोहः समायोजितः। अस्तु तावत् बालाः, भवतां कृतेऽपि कथम् अस्माभिः विस्मर्यते बालवल्लरी प्रभागः। अद्य भवतां कृते किं नीत्वा उपस्थितास्ति सुषमा कुमारी? आगच्छन्तु, जानीमः। पर्यावरण संरक्षणस्य विषये एका प्रदर्शिनी विद्यालये आयोजितास्ति। छात्राः तां प्रदर्शिनीं पश्यन्ति, शिक्षकेण सह संलापं च कुर्वन्ति। बालाः, अद्य वयं वृक्षाः सत्पुरुषाः इव विषये जानीमः। श्रीमन्, अहं जीवशास्त्रस्य पुस्तके पठामि यत् वृक्षाः शुद्धं वायुं यच्छन्ति। श्रीमन्, मम पिता अपि वदति यत् वृक्षाः पूज्याः भवन्ति। अध्यापकः वदति अत्र यत् प्रियाः छात्राः, सत्यं वृक्षाः शुद्धं वायुं, फलानि, पुष्पाणि च सर्वमपि यच्छन्ति। अतः ते पूज्याः। छायायाम् अन्यस्य कुर्वन्ति, तिष्ठन्ति स्वयम् आतपे फलानि अपि परार्थाय वृक्षाः सत्पुरुषाः इव। 10 कूप समावापि 10 वापि समः हृदः, 10 हृदः समः पुत्रः, 10 पुत्र समः द्रुमः। अहो, एषां वरं जन्म सर्वप्राणि उपजीवनं सुजनस्य इव। येषां वै विमुखाः यान्ति नार्थिनः। परोपकाराय फलन्ति वृक्षाः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकाराय इदं शरीरम् इति। प्रियाः श्रोतृवृन्दाः, एकं भारतं श्रेष्ठं भारतमिति अनुभागं स्वीकृत्य आगतः ललितमोहनः तिवारी, यो हि भाषानिबद्धानि विभिन्नानि वाक्यानि प्रस्तौति। आगच्छन्तु, एतदपि शृण्मः। प्रथमं वाक्यमस्ति, गंगा नदी भारतस्य पवित्रतमा नदी अस्ति। गंगा नदी भारत की सबसे पवित्र नदी है। ओडिया भाषा में गंगा नदी भारतर सबुठारु पवित्र नदी अटे। द्वितीयं वाक्यमस्ति, अस्याः उद्गमस्थलः गंगोत्री अस्ति। इसका उद्गम स्थल गंगोत्री है। ओडिया भाषा में एहार उत्सस्थान गंगोत्री अटे। तृतीयं वाक्यमस्ति, गंगायाः धार्मिकं, सांस्कृतिकं, आर्थिकं च महत्वम् अस्ति। गंगा का धार्मिक, सांस्कृतिक और आर्थिक महत्व है। ओडिया भाषा में गंगार धार्मिक, सांस्कृतिक एवं आर्थिक महत्व अच्छी। प्रियाः श्रोतारः, भवतां प्रतिक्रियाः अस्मान् कार्यक्रमे अभिनवताम् आनेतुं प्रेरयन्ति। अतः निवेदयामि यत् भवन्तः आकाशवाण्याः प्रसार्यमाणानां संस्कृतकार्यक्रमाणां विषये निज प्रतिक्रियाः nstsanskrit@gmail.com इत्यस्मिन् ईमेल सङ्केते प्रेषयितुं शक्नुवन्ति। अधुना समागतास्ति कार्यक्रमस्य समापनवेला। आगामिनि रविवासरे अस्मिन्नेव समये पुनः एकदा नवीनं क्षणं समादाय उपस्थिताः भविष्यामः। वयं तावत्पर्यन्तं नमो नमः।